वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरात् आगतः। इदानीं तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्य प्रथमम् अंशम् अधिकृत्य अध्यापयामि। अस्य पाठस्य मुख्याः अंशाः एते वर्तन्ते। उपोद्घातः प्रथमतः वर्तते। एवं सामान्यतः सूत्रार्थः विव्रियते। तुल्यास्य प्रयत्नम् इत्यत्र विग्रहनिरूपणे चत्वारः पक्षाः निरूप्यन्ते। तेषु पक्षेषु द्वन्द्वगर्भबहुव्रीहेः आश्रयणम्, आस्य शब्दव्युत्पत्तिः, तत्र आस्य शब्दः अतद्धितान्तो वा उत तद्धितान्तो वा इत्युच्यते। यदि अतद्धितान्तः तदानीं लौकिकास्य ग्रहणे प्रयोजनम् उच्यते। अनन्तरम् एकं वार्तिकं वर्तते। सवर्णसंज्ञायां भिन्नदेशेष्वतिप्रसङ्गः प्रयत्नसामान्यात् इति वार्तिकं तदधिकृत्य उच्यते। जबगडदशां मिधः सावर्ण्यं कुतो न भवति इति आशंका प्रस्तूयते। सिद्धन्त्वास्ये तुल्यदेशप्रयत्नम् इति न्यासान्तरम् उच्यते। तेन न्यासान्तरेण जबगडदशां मिधः सावर्ण्यं वार्यते। अनन्तरं भाष्ये सूत्रं तु भिद्यते यथान्यासमेव अस्तु इति यद्वर्तते तदधिकृत्य उच्यते। आस्य शब्दस्य तद्धितान्तता अर्थात् आस्ये भवम् आस्यम् इति उच्यते। एवं प्रयत्नः इत्यत्रापि प्रारम्भो यत्नस्य प्रयत्नः इति व्युत्पत्तिरुच्यते। अकारस्य संध्यक्षरैः एवं संध्यक्षराणाञ्च परस्परं सवर्णसंज्ञा कुतो न भवति इति आशंक्य तद्वारणमुच्यते। उदात्तादीनां सवर्णसंज्ञायाः अप्राप्तिः इति शंका प्रस्तूयते। तस्याः शंकायाः वारणमपि उच्यते। इदानीम् अस्य पाठस्य उपोद्घातः विव्रियते। प्रथमतः अस्य सूत्रस्य कः अर्थः इति विद्यार्थिनां सौकर्याय सिद्धान्तकौमुदीम् अनुसृत्य उच्यते। एवं तुल्यास्य प्रयत्नमित्यत्र कः विग्रहः इति मया उच्यते। तत्र महाभाष्ये तुल्यास्य प्रयत्नमित्यत्र द्वन्द्वगर्भबहुव्रीहिः, त्रिपदबहुव्रीहिः, पूर्वतत्पुरुषगर्भबहुव्रीहिः, परतत्पुरुषगर्भबहुव्रीहिरिति चत्वारः पक्षाः प्रस्तुताः वर्तन्ते। तेषु पक्षेषु द्वन्द्वगर्भबहुव्रीह्याश्रयणे भाष्यकाराणां का युक्तिः इति प्रदर्श्यते। आस्यमिति तद्धितान्तं वा आहोस्वित् अतद्धितान्तं वा इति विचार्य प्रथमतः अतद्धितान्तपक्षः आश्रियते। अर्थात् आस्य शब्दः मुखपर्यायः इति पक्षं स्वीकृत्य उच्यते। तत्र आस्यं मुखवाचकं कथं भवति इत्यत्र द्विविधव्युत्पत्तिः भाष्ये दृश्यते। अस्यन्ति अनेन वर्णान् इति आस्यम्, अथवा अन्नमेतत् आस्यन्दते इति आस्यम् इति द्विविधव्युत्पत्तिः।
तत्र लौकिकास्य ग्रहणे आस्योपादाने किं प्रयोजनं सूत्रे इति प्रस्तूयते। सवर्णसंज्ञायां भिन्नदेशेष्वतिप्रसङ्गः प्रयत्नसामान्यात् इति वार्तिकमधिकृत्य उच्यते। तत्र उपोद्घाते एव इदानीं मया यद्वार्तिकमुक्तं तादृशवार्तिकानुसारेण जबगडदानां परस्परं सावर्ण्यं कुतो न भवति इति आशंका क्रियते। यतः तेषां सर्वेषामपि आभ्यन्तरप्रयत्नसामान्यात् स्थानभेदेपि कुतः सावर्ण्यं न भवति इति अस्मिन् पाठ्यांशे प्रस्तूयते। तत्र सिद्धन्त्वास्ये तुल्यदेशप्रयत्नं सवर्णम् इति न्यासान्तरेण जबगडदानां सावर्ण्यं वार्यते। एवं सिद्धन्त्वास्ये तुल्यदेशप्रयत्नं सवर्णमिति न्यासे आस्यग्रहणं कुत्र विशेषणमिति विचारः क्रियते। तत्र देशविशेषणम् आस्योपादानं न भवति। यतः देशः इत्युक्तौ स्थानमेव भवति, तत् आस्ये एव वर्तते। अतः देशे आस्यस्य विशेषणं नावश्यकमिति उक्त्वा प्रयत्नविशेषणमेव आस्योपादानम् इत्युच्यते। तत्र अयं न्यायः तत्र प्रस्तूयते सम्भवव्यभिचाराभ्यां स्याद्विशेषणमर्थवतो इति। तत्र बाह्यप्रयत्नव्युदासाय आस्योपादानं नाम आस्ये प्रयत्नः इत्युक्तौ आभ्यन्तरप्रयत्नस्यैव ग्रहणं भवति, बाह्यप्रयत्नस्य ग्रहणं न भवति, बाह्यप्रयत्नः निराकृतो भवति इति। अस्मिन् सन्दर्भे बाह्यप्रयत्नाः के इति तेऽपि निरूप्यन्ते। सूत्रं तु भिद्यते यथान्यासमेवास्तु इति कल्पः अनन्तरं प्रस्तूयते। आस्य शब्दस्य तद्धितान्तता इत्युक्तौ आस्ये भवम् आस्यमिति उच्यते। तत्र जबगडदानां परस्परं सावर्ण्यवारणमपि क्रियते। प्रारम्भो यत्नस्य प्रयत्नः इति व्युत्पत्तिरपि प्रदर्श्यते। अनन्तरम् अकारस्य सन्ध्यक्षरैः एवं सन्ध्यक्षराणाञ्च परस्परं कुतः सवर्णसंज्ञा न भवति इति आशङ्क्यते। सा च आशंका वार्यते। एवं उदात्तादीनां सवर्णसंज्ञायाः अप्राप्तिः प्रस्तूयते, स च दोषः वार्यते। एवं रीत्या अयम् उपोद्घातः भवति अस्य पाठस्य। सूत्रस्य सामान्यतः अर्थः विव्रियते। तत्र तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र सिद्धान्तकौमुद्याम् एवं अर्थः वर्णितः। आस्यञ्च प्रयत्नश्च आस्य प्रयत्नौ तुल्यौ आस्य प्रयत्नौ यस्य तत् तुल्यास्य प्रयत्नम् इति। नाम आस्यमित्युक्तौ स्थानं, प्रयत्नः इत्युक्तौ आभ्यन्तरप्रयत्नः। एतद्द्वयं यस्य अक्षरस्य एनाक्षरेण तुल्यं भवति तत् वर्णद्वयं सवर्णं भवति इति सूत्रस्य अर्थः भवति। उदाहरणम् अकारस्य आकारः सवर्णः भवति। कथमित्युक्तौ अकारस्य यत् स्थानं कंठस्थानम् एवं यः प्रयत्नः विवृतप्रयत्नः तदेव स्थानं स एव प्रयत्नः आकारस्यापि भवति इति कृत्वा अकारस्य आकारस्य च परस्परं सवर्णसंज्ञा वर्तते। एवं रीत्या सिद्धान्तकौमुद्यां सामान्यतः सूत्रस्य अर्थः विवृतः। भवतां सर्वेषां सौकर्याय प्रथमतः मया अयमर्थः प्रस्तुतः। यतः महाभाष्ये
आरम्भे एव तत्र चत्वारः पक्षाः तुल्यास्य प्रयत्नम् इत्यत्र चत्वारः पक्षाः प्रस्तुताः वर्तन्ते। तत्र द्वन्द्वगर्भबहुव्रीहिः प्रथमः पक्षः इत्युक्तौ आस्यञ्च प्रयत्नश्च आस्यप्रयत्नं जातिरप्राणिनामिति एकवद्भावः तुल्यम् आस्यप्रयत्नं यस्य तत् तुल्यास्य प्रयत्नं यस्य तत् इत्युक्तौ तत् वर्णद्वयम् इत्यर्थः। अयं द्वन्द्वगर्भबहुव्रीहिः भवति। प्रथमतः द्वन्द्वः कृतः मया, अनन्तरं तेन द्वन्द्वेन साकं बहुव्रीहिः कृतः। पुनः मया उच्यते आस्यञ्च प्रयत्नश्च आस्यप्रयत्नम् अयं द्वन्द्वः तुल्यम् आस्यप्रयत्नं यस्य तत् तुल्यास्य प्रयत्नम् इति। अनन्तरं द्वितीयः पक्षः त्रिपदबहुव्रीहिः तुल्यः आस्ये प्रयत्नः यस्य तत् तुल्यास्य प्रयत्नम् इति। अयं त्रिपदबहुव्रीहिः व्यधिकरणबहुव्रीहिरपि भवति। साधारणतः बहुव्रीहि समासः समानाधिकरणबहुव्रीहिः भवति, परन्तु अत्र व्यधिकरणबहुव्रीहिः अयम्। तृतीयपक्षः पूर्वतत्पुरुषगर्भबहुव्रीहिः अर्थात् तुल्ये आस्यः तुल्यास्यः तुल्यास्यः प्रयत्नः यस्य तत् तुल्यास्य प्रयत्नम् इति। प्रथमतः पूर्वं तत्पुरुषः कृतः पूर्वमित्युक्तौ तुल्यास्य पदयोः तत्पुरुषः कृतः, अनन्तरं तेन तत्पुरुषेण प्रयत्नशब्देन साकं बहुव्रीहिसमासः कृतः। चतुर्थः पक्षः परतत्पुरुषगर्भबहुव्रीहिः आस्ये प्रयत्नः आस्यप्रयत्नः इति अनन्तरपदयोः तत्पुरुषसमासः कृतः। तेन तत्पुरुषसमासेन इदानीं तुल्यशब्देन साकं बहुव्रीहिसमासः क्रियते। तुल्यः आस्यप्रयत्नः यस्य तत् तुल्यास्य प्रयत्नम् इति। परतत्पुरुषगर्भबहुव्रीहिरयम्। तत्र सिद्धन्त्वास्ये इत्यादि वार्तिकेन भिन्नस्थानिनां कुतः सवर्णसंज्ञा न भवति इति भाष्यकारैः आशंका क्रियते। सा च आशंका प्रथमपक्षे युज्यते इति कृत्वा तत्र प्रथमपक्षाश्रयणे भाष्यकाराणां युक्तिरपि प्रदर्श्यते। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रमधिकृत्य इदानीम् अस्माभिः कश्चन अर्थः ज्ञातः। तत्र आस्यशब्दस्य का व्युत्पत्तिः इति अंशः इदानीं मया विव्रियते। तत्र अयं शब्दः द्विविधरीत्या भवितुमर्हति। तद्धितान्तं वा अतद्धितान्तं वा एतत् शब्दस्वरूपम्। आस्ये भवम् आस्यम् इति तद्धितान्तमपि वक्तुं शक्यते। भवार्थे शरीरावयवाद्यत् इति सूत्रेण यत्प्रत्यये आस्यशब्दः निष्पादितः भवति, अथवा अतद्धितान्तमपि एतत् शब्दस्वरूपं भवितुमर्हति। आस्यमित्युक्तौ मुखमित्यर्थः। अत्र प्रथमतः अयं शब्दः अतद्धितान्तः मुखवाची इति विषयः प्रस्तूयते। कथं मुखम् आस्यं भवति इत्यत्र व्युत्पत्तिः मया प्रदर्श्यते। अस्यन्ति अनेन वर्णान् इति आस्यम्। अस्यन्ति इत्युक्तौ उच्चारयन्ति इत्यर्थः। अनेन मुखेन वर्णान् उच्चारयन्ति इत्यर्थे आस्यशब्दः निष्पन्नो भवति। अन्यरीत्यापि आस्यशब्दस्य व्युत्पत्तिः वक्तुं शक्यते।
अन्नमेतत् आस्यन्दते इति आस्यम्। अत्र भवतां सर्वेषाम् अयं सन्देहः भवति, अन्नम् एतत् इति। यतः प्रथमायामपि अन्नम् इति रूपं भवति, द्वितीयायामपि अन्नम् इति रूपं भवति। एवम् एतत् इति प्रथमाविभक्तावपि भवति, द्वितीयाविभक्तावपि भवति। अतः अस्य सन्देहस्य वारणार्थं मया इदमुच्यते, अन्नम् इति प्रथमाविभक्त्यन्तं रूपं कर्तृवाचकम्, एतत् इति द्वितीयाविभक्त्यन्तं रूपम्। अन्नम् एतत् इत्युक्तौ मुखम्, आस्यन्दते द्रवीकरोति इति आस्यम्। अतः अनया व्युत्पत्त्या आस्य शब्दः मुखवाची भवति। तत्र अन्येष्वपि दृश्यते इति तत्र आङ्पूर्वकस्यन्दधातोः डप्रत्यये डित्वसामर्थ्यात् अभस्यापि टेः लोपे प्रकृते स्यन्दधातुगत अन्द इत्यस्य लोपे आस्यु आस्य इति शब्दः निष्पन्नो भवति। अतः आस्य शब्दः अतद्धितान्तः मुखवाची अत्र प्रथमतः स्वीकृतः। अनन्तरं प्रयत्नशब्दस्य व्युत्पत्तिः, प्रयतनं प्रयत्नः, प्रपूर्वकयतधातोः नङ् प्रत्यये प्रयत्नशब्दः निष्पन्नो भवति। तत्र प्रयत्नः इत्युक्तौ आभ्यन्तरप्रयत्नोऽपि भवितुमर्हति, एवं बाह्यप्रयत्नोऽपि भवितुमर्हति। तत्र लौकिक आस्यग्रहणात् आभ्यन्तरप्रयत्न एव अत्र स्वीकर्तुं शक्यते, बाह्यप्रयत्नः स्वीकर्तुं न शक्यते। इदमेव लौकिकास्यग्रहणे आस्योपादाने प्रयोजनमिति अस्माभिः मन्तव्यम्। महाभाष्ये सवर्णसंज्ञायां भिन्नदेशेष्वतिप्रसङ्गः प्रयत्नसामान्यात् इति वार्तिकं प्रवृत्तं वर्तते। वार्तिकस्य अयमर्थः, अस्यां सवर्णसंज्ञायां भिन्नदेशेषु अर्थात् भिन्नस्थानेषु अतिप्रसङ्गः सवर्णसंज्ञा प्रसङ्गः कुतः प्रयत्नसामान्यात्, प्रयत्नस्य एकत्वात् इति वार्तिकस्य अर्थः। तत्र सिद्धान्तकौमुद्यामेव केषां केषां वर्णानां कानि कानि स्थानानि इति निरूपितं वर्तते। अकुह विसर्जनीयानां कंठः, इचुयशानां तालु, ऋटुरसाणां मूर्धा, लुतुलसानां दन्ताः, उपूपद्मानीयानामोष्ठौ इत्येवं रीत्या तत्तद्वर्णानां तत्तत् स्थानानि निरूपितानि वर्तन्ते। इदानीं सूत्रं किमस्ति? तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रमस्ति। तत्र विग्रहः कथम् अस्माभिः उक्तः? आस्यञ्च प्रयत्नश्च आस्य प्रयत्नं, तुल्यम् आस्य प्रयत्नं यस्य ततु तुल्यास्य प्रयत्नमिति द्वन्द्वगर्भ बहुव्रीहिः अस्माभिः उक्तः। अस्मिन् पक्षे जबगडदानां परस्परं सवर्णसंज्ञा प्राप्नोति।
तत्र आभ्यन्तर प्रयत्न निरूपणावसरे तत्र स्पृष्टं प्रयत्नं स्पर्शानाम् इत्युक्तम्। स्पर्शाक्षराणां स्पृष्टप्रयत्नः इत्युक्तम्। कादयो मावसानाः स्पर्शाः इत्युक्तम्। ककारात् प्रभृति मकारपर्यन्तं ये वर्णाः तेषां सर्वेषां स्पृष्टप्रयत्नः इत्युक्तम्। इदानीं जबगडदानां स्पृष्टप्रयत्नः सदृशः वर्तते। एवञ्च आभ्यन्तर प्रयत्न सामान्यात् तेषाम् अक्षराणां सवर्णसंज्ञा प्राप्नोति। यद्यपि स्थानं तु भिन्नं तथापि सूत्रतः प्रयत्नैक्ये सवर्णसंज्ञा इत्यर्थः लब्धः। द्वन्द्वगर्भबहुव्रीहि समासात् प्रयत्नैक्यं वर्तते, अतः सवर्णसंज्ञा प्राप्नोति। एतां सवर्णसंज्ञां वारयितुं सिद्धन्त्वास्ये तुल्यदेशप्रयत्नं सवर्णम् इति न्यासान्तरं प्रवृत्तम्। अर्थात् तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्थाने अयं न्यासः भवति सिद्धन्त्वास्ये तुल्यदेशप्रयत्नं सवर्णम् इति। आस्ये देशः प्रयत्नश्च ययोः वर्णयोः तुल्यौ भवतः तयोः वर्णयोरेव सवर्णसंज्ञा भवति इत्यर्थः लभ्यते। इदानीं जबगडदानां प्रयत्नस्य ऐक्येपि देशस्य एकता नास्ति। देशः इत्युक्तौ स्थानमर्थः। तत्र जकारस्य इचुयशानान्तालु इति तालुस्थानं, बकारस्य उपूपद्मानीयानाम् ओष्ठौ इति ओष्ठस्थानं, गकारस्य अकुहविसर्जनीयानां कण्ठः इति कण्ठस्थानम्, एवं दकारस्य लुतुलसानां दन्ताः इति दन्तस्थानं, डकारस्य रुडुरषाणां मूर्धा इति मूर्धस्थानम्। अतः एतेषाम् अक्षराणां स्थानं भिन्नं भिन्नं वर्तते। स्थानम् एकं नास्ति इति कृत्वा एतेषाम् अक्षराणां परस्परं सवर्णसंज्ञायाः प्राप्तिः नास्ति। एवञ्च तुल्यास्य प्रयत्नं सवर्णमिति सूत्रस्थाने सिद्धन्त्वास्ये तुल्यदेशप्रयत्नं सवर्णमिति न्यासः कृतः। सिद्धन्त्वास्ये तुल्यदेशप्रयत्नं सवर्णम् इति न्यासः अस्माभिः स्वीकृतः। अत्र आस्ये इति कुत्र विशेषणम् इति अस्माभिः विचारणीयम्। यतः देशशब्दः अत्र श्रूयते, प्रयत्नशब्दः श्रूयते। देशविशेषणं वा उत प्रयत्नविशेषणं वा इति आस्यग्रहणम्। यदि देशविशेषणम् इति भवद्भिः उच्यते तथा वक्तुं न शक्यते इति मया उच्यते। यतः देशः इत्युक्तौ स्थानं तद् आस्ये एव वर्तते। कुत्र अन्यत्र वर्तते? कुत्र अन्यत्रापि न वर्तते। अतः आस्ये वर्तमानः देशः इति कुतः वक्तव्यम्? अत्र एकः न्यायः अपि वर्तते। सम्भवव्यभिचाराभ्यां
स्याद्विशेषणम् अर्थवतो इति। किञ्चित् विशेषणं कर्तव्यम् इत्युक्तौ तत्र संभवेन भाव्यं व्यभिचारेणापि भाव्यम्। उदाहरणं मया दीयते। नीलो घटः इति अस्माभिरुच्यते। तत्र नीलगुणः घटे विशेषणं संभवः अस्ति। नीलघटस्य संभवात् व्यभिचारोऽप्यस्ति, अनीलघटोऽप्यस्ति पीतघटः। अतः संभवव्यभिचारौ तत्र वर्तेते इति कृत्वा तद्विशेषणं सार्थकं भवति नीलो घटः इत्यादौ। अत्र आस्ये भवः इत्युक्तौ संभवः यद्यपि वर्तते, आस्ये वर्तमानः देशः इत्युक्तौ यद्यपि संभवः वर्तते, परन्तु व्यभिचारः नास्ति। आस्ये अवर्तमानस्य देशस्य अभावात्। अतः इदम् आस्योपादानं न देशविशेषणं किन्तु प्रयत्नविशेषणं। तत्र संभवव्यभिचारो वर्तेते। तत्र आस्ये वर्तमानः प्रयत्नः इत्युक्तौ आभ्यन्तरप्रयत्नस्य संभवः अस्ति। आस्ये अवर्तमानः प्रयत्नोऽप्यस्ति बाह्यप्रयत्नः। अतः संभवव्यभिचारौ वर्तेते इति कृत्वा आस्योपादानं प्रयत्नविशेषणमेव इति अस्माभिः वक्तव्यम्। तत्र सिद्धान्तकौमुद्यामेव बाह्यप्रयत्नाः निरूपिताः वर्तन्ते। इदानीं मया इदं वक्तव्यम्। इदमास्योपादानं बाह्यप्रयत्नव्युदासाय इत्युक्तम्। यदा आस्योपादानं प्रयत्नविशेषणं तदा आभ्यन्तरप्रयत्नाः एव गृहीता भवन्ति, बाह्यप्रयत्नाः गृहीता न भवन्ति। विवारः संवारः श्वासो नादो घोषो घोषो अल्पप्राणो महाप्राण उदात्तोनुदात्तस्वरितश्चेति इति तत्र बाह्यप्रयत्नाः निरूपिताः सन्ति सिद्धान्तकौमुद्याम्। इदानीम् एतावत्पर्यन्तम् अस्माभिः किमुक्तं? संभवव्यभिचाराभ्याम् इदम् आस्योपादानं प्रयत्नविशेषणमेव न तु देशविशेषणम् इति। वस्तुतः अत्र महाभाष्यपरिशीलने इदमास्यग्रहणं देशविशेषणमपि इत्यपि ज्ञायते। तत्र यथा तृतीयाः तथा पञ्चमाः आनुनासिक्यवर्जम् इति भाष्येण अयं विषयः ज्ञायते। तत्र प्रयोजनमपि वर्तते। ककारस्य ङकारस्य च सवर्णसंज्ञा इष्टा। इदानीं स्थानं भिद्यते। तत्र ङकारस्य नासिकास्थानं, ककारस्य तु नासिकास्थानं नास्ति। अतः इदम् आस्यग्रहणं देशविशेषणम् इत्युक्तौ आस्ये वर्तमानः देशः इत्युक्तौ तत्र नासिका भिन्नस्थानमेव स्वीकर्तव्यं। यद्यपि आस्ये वर्तमानस्थानमेव नासिकास्थानं, परन्तु मुखनासिकावचनोनुनासिकः इत्यत्र मुखशब्दस्य नासिकाशब्दस्य च पृथक् पृथक् कथनात् तत्साहचर्यादत्रापि आस्ये वर्तमानः देशः इत्युक्तौ नासिकाभिन्नस्थानमेव भवति। तच्च स्थानं कण्ठस्थानं ककारस्य ङकारस्य च तुल्यं वर्तते इति कृत्वा सवर्णसंज्ञासिद्धौ न कोऽपि दोषः। अतः अयमर्थः ध्वन्यते इति अयं विषयः भाष्यकाराणां गूढाशयः इति मया प्रतिपादितः। सिद्धन्त्वास्ये तुल्यदेशप्रयत्नमिति न्यासान्तरेण इदानीं भाष्यं प्रवृत्तं वर्तते। अस्मिन् न्यासे
प्रथमतः ह्रस्वः दीर्घः प्लुतश्चेति अकारः त्रिविधः। एकैकः उदात्तानुदात्तस्वरितभेदेन त्रिविधः। एवं रीत्या ह्रस्वः त्रिविधः, दीर्घः त्रिविधः, प्लुतश्च त्रिविधः, आहत्य नवविधः। एवं नवविधोऽप्यकारः अनुनासिक अननुनासिकभेदेन अष्टादशविधः भवति। एवञ्च अस्य अष्टादश भिन्नस्य अकारस्य परस्परं सवर्णसंज्ञा न प्राप्नोति। कुतः इत्युक्तौ काकलकस्य अधस्तात् उपजतृस्थानम् अवर्णस्य एके इच्छन्ति। इदञ्च स्थानम् आस्यगतं नास्ति। आस्ये अवर्तमानं बाह्यम् इदं स्थानम्। एवञ्च आस्ये वर्तमानः यः देशः, यः प्रयत्नः, तयोः तुल्यता अत्र नास्ति इति कृत्वा अष्टादशविधस्य अकारस्य परस्परं कथं सवर्णसंज्ञा इति प्रश्नः। अत्र भाष्यम् एवं वर्तते, सर्वमुखस्थानम् अवर्णम् एके इच्छन्ति इति। तत्र मुखमेव स्थानं सर्वविधस्यापि अकारस्य इति भाष्यकाराणां वचनम्। एवञ्च आस्ये वर्तमानस्थानमेव अत्र स्थानम् अकारस्य इति न दोषः। अत्र इयं शङ्का उदेति, कण्ठादिस्थानम् आस्ये वर्तमानं भवति, परन्तु आस्यमेव कथम् आस्ये वर्तमानं भवति इत्युक्तौ व्यपदेशिवदेकस्मिन् इति परिभाषया अत्र निर्वाहः वक्तव्यः। असहाये व्यपदेशिवद्भावः, विशिष्टः अपदेशः व्यपदेशः, व्यपदेशः अस्यास्तीति व्यपदेशी, व्यपदेशिना तुल्यं व्यपदेशिवतु इति। एवञ्च आस्येपि आस्यगतत्वं व्यपदेशिवद्भावेन वक्तव्यम्। एवञ्च अस्मिन् न्यासे आस्ये तुल्यदेशप्रयत्नं सवर्णमिति न्यासे न कोऽपि दोषः, परन्तु सूत्रं तु भिद्यते इत्येव तु दोषः वर्तते। यतः तुल्यास्य प्रयत्नं सवर्णमिति सूत्रस्थाने आस्ये तुल्यदेशप्रयत्नं सवर्णमिति सूत्रं कर्तव्यम्, अतः सूत्रं तु भिद्यते इति दोषस्तु अनुवर्तते अस्मिन् पक्षे। सिद्धन्त्वास्ये तुल्यदेशप्रयत्नम् इति न्यासान्तरे सर्वदोषवारणेपि सूत्रं तु भिद्यते इति दोषः अनुवर्तते इति मया उक्तम्। अतः भाष्यकारैः इदमुच्यते, तुल्यास्य प्रयत्नं सवर्णम् इत्येव न्यासः अस्तु। सिद्धन्त्वास्ये तुल्यदेशप्रयत्नं सवर्णमिति नैव वक्तव्यम्। इदानीम् अस्मिन् पक्षे आस्य शब्दः अतद्धितान्तः इति नैव उच्यते अस्माभिः, किन्तु आस्य शब्दस्य तद्धितान्तता अस्माभिरुच्यते। आस्ये भवम् आस्यम्, आस्ये वर्तमानम् इत्यर्थः। एवञ्च तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र आस्य शब्दस्य स्थानमर्थः, स्थानं प्रयत्नश्च ययोः वर्णयोः तुल्यौ भवतः तयोः वर्णयोः परस्परं सवर्णसंज्ञा भवति इति कल्पः आगतः। इदानीं भिन्नस्थानानां जपगडदानां परस्परं सवर्णसंज्ञा वारिता, तेषां वर्णानां स्पृष्टप्रयत्नस्य साम्येपि स्थानस्य ऐक्याभावात् स्थानं भिन्नं भिन्नं वर्तते। जकारस्य स्थानमेकं तालु, बकारस्य स्थानं भिन्नं, गकारस्य स्थानं भिन्नं, डकारस्य स्थानं भिन्नं, दकारस्य स्थानं भिन्नं।
अतः स्थानभेदः वर्तते एतेषाम् अक्षराणाम् इति कृत्वा एतेषाम् अक्षराणां परस्परं सवर्णसंज्ञा न भवति। अनन्तरम् इदमपि वक्तव्यं प्रयत्नश्च विशेषितः इति। न हि प्रयतनं प्रयत्नः किन्तु प्रारम्भो यत्नस्य प्रयत्नः इति। यतः सामान्यतः प्रयत्नः इत्युक्तौ बाह्यप्रयत्नोऽपि गृह्येत आभ्यन्तरप्रयत्नवत्। तद्वारणार्थं प्रारम्भो यत्नस्य प्रयत्नः इति व्युत्पत्तिः आश्रयणीया। प्रारम्भो यत्नस्य इत्युक्तौ आभ्यन्तरप्रयत्ने एव भवति, बाह्यप्रयत्नः वारितो भवति। एवञ्च ययोः वर्णयोः स्थानाभ्यन्तरप्रयत्नयोः ऐक्यं वर्तते, तयोः वर्णयोः परस्परं सवर्णसंज्ञा भवति इति अर्थः लब्धः। यथान्यासेऽपि न कोऽपि दोषः। तुल्यस्य प्रयत्नं सवर्णमिति सवर्णसंज्ञा विधायकेन अनेन सूत्रेण अकारस्य एङोश्च परस्परं सवर्णसंज्ञा अनिष्टा यद्यपि सा प्राप्नोति। कथमित्युक्तौ एङ् इत्युक्तौ एकारः ओकारश्च, तयोः वर्णयोः आरम्भे यः अकारः वर्तते तेन अकारेण साकं स्वतन्त्रस्य अकारस्य स्थानप्रयत्नसाम्यात् अकारस्य एङोश्च परस्परं सवर्णसंज्ञा प्राप्नोति। सवर्णसंज्ञायां को दोषः इत्युक्तौ गव्यम् इत्यत्र गो या इति स्थिते यसेति च इति सूत्रेण अकारस्य विधीयमानः लोपः ओकारस्यापि प्राप्नोति इत्युक्तौ सः दोषः नास्ति। अकारस्य एङोश्च सवर्णसंज्ञापत्तिः नास्ति। कथमित्युक्तौ प्रश्लिष्टौ इमौ वर्णौ एङौ। तत्र विवेकः नास्ति, अकार विवेकः नास्ति। अतः अकारस्य अनयोश्च स्थानप्रयत्नसाम्यं नास्ति इति कृत्वा सवर्णसंज्ञापत्तिः नास्ति। तर्हि अकारस्य ऐचोश्च कुतः सवर्णसंज्ञा नास्ति इत्याशङ्का वर्तते। ऐच् इत्युक्तौ ऐकारः औकारश्च, तत्र विवेकः अनुभूयते अकारस्य। अतः स्वतन्त्र अकारेण साकम् ऐचोः सवर्णसंज्ञापत्तिः कुतः नास्ति इति। सवर्णसंज्ञायां को दोषः इत्युक्तौ नाव्यम् इत्यत्र औकारस्य लोपापत्तिः नौ या इति स्थिते यस्येति च सूत्रेण अकारस्य विधीयमानो लोपः औकारस्यापि प्राप्नोति। अत्र इदं समाधानम्। अत्र यः अकारः वर्तते ऐकारे औकारे च सः अकारः विवृततरः। यमौ अवर्णौ विवृततरौ स्वतन्त्रकारस्य प्रयत्नः विवृतः। अतः प्रयत्नसाम्यं नास्ति इति कृत्वा सः दोषः नास्ति। तर्हि पुनः अयं प्रश्नः उदेति, तर्हि एङोः इत्युक्तौ मम अभिप्रायः एकारस्य ओकारस्य एवं ऐचोश्च परस्परं सवर्णसंज्ञा कुतः नास्ति इति। यतः तत्र स्थानसाम्यमस्ति, कण्ठस्थानसाम्यमस्ति, एवं प्रयत्नसाम्यमस्ति, विवृतप्रयत्नसाम्यमस्ति। तद्दोषवारणाय एवम् उच्यते, सः दोषः नास्ति। ఏదైతోః కంఠతాలు ఓదౌతోః కంఠోష్ఠం। एवञ्च केवल कंठस्थानं नास्ति, स्थानान्तरमपि तत्र वर्तते। अतः परस्परं सवर्णसंज्ञायाः आपत्तिः नास्ति। पुनः शङ्का उदेति, उदात्तादीनां कथं सवर्णसंज्ञा सिद्ध्यति इति। न प्राप्नोति इति आशंका।
अतः तत्र उदात्तादिजनकयत्नस्य आभ्यन्तरकार्यकरत्वेन आभ्यन्तरप्रयत्नत्वं तत्र वर्तते। सः भिन्नः इति कृत्वा कथं सवर्णसंज्ञा सिद्ध्यति इति तत्र प्रश्नः भवति। तत्र इदं समाधानं गुणाः अभेदकाः इति। यत्र यत्नः वर्तते अस्ति दधि सख्यक्ष्णामनङ्गुदात्तः इति तदेव ज्ञापकं वस्तुतः अभेदकत्वपक्षे। तत्र प्रयत्नः अस्ति, तादृशप्रयत्नसद्भावे एव गुणानां भेदकत्वम् अन्यथा गुणानाम् अभेदकत्वम् इति। अतः उदात्तादीनां परस्परं भेदेपि सवर्णसंज्ञायाः अप्राप्तिशङ्का नास्ति। अतः तुल्यास्य प्रयत्नं सवर्णमिति यथा श्रुतन्यासेपि न कोऽपि दोषः। एतावत्पर्यन्तम् अस्माभिः किमुक्तं? तुल्यास्य प्रयत्नं सवर्णमिति सूत्रे प्रयत्नशब्दस्य प्रारम्भो यत्नस्य इति व्युत्पत्तिः स्वीकृता आभ्यन्तरप्रयत्नसङ्ग्रहार्थं। वस्तुतः प्रारम्भो यत्नस्य प्रयत्नः इति व्युत्पत्तिः नैव आद्रियते। प्रयत्नमेव प्रयत्नः, सः यः कोऽपि भवतु, तद्धितान्तमेव आस्यम्, आस्यभवम् आस्यमिति। तत्र प्रयत्नं प्रयत्नः इत्युक्तौ आभ्यन्तरः भवति बाह्योऽपि भवति, परन्तु यत् समानं तदेव आश्रयिष्यते। तत्र प्रयत्नमध्ये यत् साम्यं वर्तते, प्रयत्नसाम्यं वर्तते, तदाधारीकृत्य सवर्णसंज्ञा उच्यते। तत्र सत्येव हि भेदे सवर्णसंज्ञा इत्यपि भाष्ये उक्तं। भेदाधिष्ठाना हि सवर्णसंज्ञा इति। झरोझरि सवर्णे इति सूत्रे सवर्णग्रहणमेव तत्र ज्ञापकं। तत्र झरोझरि इत्युक्तौ यथासङ्ख्यवारणार्थं तत्र सवर्णे इत्युक्तं। तत्र शिन् ड ढि इत्यवस्थायां झरोझरि सवर्णे हलः परस्य झरः लोपः स्यात् सवर्णे झरि। हल् इत्युक्तौ नकारः, हलः परः झर् इत्युक्तौ डकारः, तस्य सवर्णः झर् इत्युक्तौ ढकारः परः शिण्ढि इति रूपं भवति। तत्र सर्वात्मना साम्यम् अपेक्षितम् इत्युक्तौ डकारस्य अल्पप्राणप्रयत्नः, ढकारस्य महाप्राणप्रयत्नः, सावर्ण्यमेव नास्ति। अतः कृते सवर्णग्रहणेपि तत्र दोषः न वारितः इति कृत्वा सवर्णग्रहणं व्यर्थं स्यात्। अतः सत्येव हि भेदे तत्र सवर्णसंज्ञा इति वक्तव्यं, कस्यचन प्रयत्नस्य भेदेपि। एवञ्च उदात्तादीनामपि उदात्तादिभेदेपि सवर्णसंज्ञा सिद्ध्यत्येव इति भाष्ये प्रतिपादितं वर्तते।